केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। हस्तौ प्रक्षालनं गोविंदाय नमो नमः। ओम य पवित्रः पवित्रो वा सर्वावस्थांगदोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सवायाभ्यन्तरः सुधि। ओम पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादु पुण्डरीकाक्षः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेभिः स्वस्ति नो बृहस्पतिर्दधातो द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोघदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि जतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुप्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतो। श्रीमन्महागणाधिपतये नमः। विश्वेशं माधवं दुंडिं दंडपाणिं च भैरवं वंदे काशीं गुहां गंगां भवानी मणिकर्णिकां वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं गुरुमे देवा सर्वकार्येषु सर्वदा विनायकं गुरुं भानुर्ब्रह्मविष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः। सङ्कल्पः हस्ते जलाक्षतभुजपाणिं गृहीत्वा सङ्कल्पं स्मरेयुः। ओम तिथि विष्णुस्तथा वारं नक्षत्रं विष्णुरेव च योगस्याकरणं चैव सर्वं विष्णुमयं जगत। ओम विष्णुरविष्णुरविष्णुः। श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञः प्रवर्तमानस्याद्य श्रीब्राह्मणो निये द्वितीय प्रारथे श्रीस्वीतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलि प्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्याव्रते गदीशान्तर्गते अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः उत्तरवाहिन्याः पश्चिमे दिग्भागे प्रभवादिषष्ठी संवत्सराणाम मध्ये पिङ्गलनामाब्द संवत्सरे श्रीसूर्ये सोम्यायणीयाम्यगूलः वृषमऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे ज्येष्ठमासे शुक्ले पक्षे शुक्लपक्षीय अद्य द्वादश्यायां महापर्वण पुण्यतिथौ भौमवासराणवितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे शुग्रहेषु यथा यथा राशियस्थानैस्थितेषु सत्सु एवं ग्रहगुणगणविशेषणविशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः। समस्तदेशवासिणां प्रतिनिधिभूतोऽहम् आत्मनः श्रुतिस्मृतिपुराणोक्त वेदोक्तशास्त्रोक्त पुण्यफल्य प्राप्त्यर्थम् शरीरे आरोग्यता प्राप्त्यर्थम् सर्वत्र यश विजय कीर्तिलाभादि प्राप्त्यर्थम् विशेषतः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत् इति कामनयाः। श्रीगङ्गादेवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरी गङ्गादेवी पूजनम् अहं करिष्ये। तत्रादौ निर्विघ्नतासनसिद्ध्यर्थम् आदौ गणेशयम्बिकयोः स्मरणं जागरिष्ये। ॐ मङ्गलानन्द्वा गणपति गुंहवामहे प्रियाणान्द्वा प्रियपति गुंहवामहे निधिनान्द्वा निधिपति गुंहवामहे
गर्भसो मम अहम जानी गर्भदम त्वम जासि गर्भदम अम्बे अम्बिके बालिके नमान यदि कसन सस्य स्वगः सुभद्रिकां कम्बेलवासिनीम् ध्यायि ध्यानम् समर्पयामि श्रीगणेशाम्बिकाभ्याम् नमः मातेश्वरि गङ्गादेवी पूजनम् अथध्यानम् नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै निहता प्रणता स्मताम् ध्यायि ध्यानम् समर्पयामि मातेश्वरि गङ्गादेव्यै नमः एतानि पाद्यम् अर्घ्यम् मुखे आत्मनियम् सर्वाङ्गे स्नानीयम् जलम् समर्पयामि यथ पय स्नानम् ॐ पयः पृथिव्यां पयवो खादेघुपय दिव्यन्तरिक्षे पयोधाः पयस्वदेः प्रदिशः सन्तु मह्यम् पयस्नानम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः पयस्नानम् ते सुद्योदकस्नानम् ॐ देवस्य त्वासविदुः प्रसवेष्णोर्बाहुभ्यां पूष्णो हस्ताभ्याम् सुद्योदकस्नानीयम् जलम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः गन्धाक्षत पुष्पाणि ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां गरेशणीम् ईश्वरीं सर्वभूतानां दामिहोभवये श्रियाम् अक्षण्णमीमदन्तसव प्रिया अधूखदा स्तोखद स्वभाणवो विप्राणविष्ठयामदि जोजानविन्द्रदे हरे ओखदेः प्रतिमोदध्वं पुक्पवदेः प्रसुवरेः असवा इव सजद्वरेर्भेरुदा पारयिष्वः काण्डात् काण्डात् प्ररोहन्ति परुघः परुघस्परे एवाणो दुर्भे व्रदनु सहद्रेण सदेन च नमो विल्मिने जगवदिने च नमो भर्मिने च परुधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च इदं विस्तुर्विजग्रमेत्रे धाणि दधे पदम् समूढमस्य वाग्मु सुरेशवाः गन्धाक्षत पुष्पाणिं दुर्वाङ्गुराणि बिल्वपत्राणि वा तुलसीदलाणिं समर्पयामि मातेश्वरि गङ्गादिव्यै नमः ॐ अहिरिव भोगैः व्रजेति बाहुञ्जाय हेतिं परिबाधमानः हस्तगणो विश्वाप्पयुणानि विद्वान् पुमान् पुमाग्गुसं परिबाधुभिस्वदः सिन्धोरिव प्राध्वणे सुधनासोपादप्रमियः पदयं दिजिह्वाः ृतस्य धार अरुकोणपाजिकाष्टाभिन्दन्नोर्मिभिः पिण्वमाणः सौभाग्यद्रव्याणिं सिन्दुराभूषणम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः नैवेद्यमाहुं नाभ्या आसीदन्तरिक्षज्ञो श्रीस्नोर्जौः समवर्तदा पद्भ्यां भो मृदिदा।